नात्तस्या प्रतिमस्य मेरुशिखरे सज्जा विभो शैशवे रूपालोकनविस्मया ऋतरस भ्रान्त्या ब्रह्मचक्षुषा उन्मुष्टं नयन प्रभाधवलितं क्षीरोदकाशङ्कया वक्त्रं यस्य पुनः पुनः सजयति श्रीवर्धमानोजिनः हंसां साहतपद्मरेणुकपिश श्रीराणवा भोभृतैः कुम्भैरप्सरसां पयोधरभर प्रस्पर्दिभिः काञ्चनैः येषां मन्दररत्नशैलशिखरे जन्माभिषेककृतः सर्वैः सर्वसुरेश्वरगणैः तेषां नमो हतं क्रमाम् अरहत् वक्त्रप्रसूतं गणधररचितं द्वादशाङ्गं विशालं चित्रं भवतयुक्तं मुनिगणऋषभैः धारितं बुद्धिमद्भिः मोक्षाग्रद्वारभूतं व्रतचरणफलं ग्रह्यभावप्रदीपं भक्त्या नित्यं प्रपदे श्रुतमहमखिलं सर्वलोकैकसारं निष्पं कव्योमनीलद्युतिमलसदृशं बालचन्द्राभदष्ट्रं मन्तं घण्टारवेण प्रसुतमदजलं पूरयन्तं समन्तात् आरूढो दिव्यनागं विचरति गगने कामदकामरूपी यक्ष सर्वानुभूतिर्दिशतु मम सदा सर्वकार्येषु सिद्धिम्।